नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं तापसवत्सराजम् इति नाटकस्य 37 भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। तापसवत्सराजं कीदृशं काव्यं भवति? दृश्यकाव्यं। तापसवत्सराजं नाटकं केन रचितम्? अनङ्गहर्षेण। तापसवत्सराज नाटके कति अंकाः सन्ति? 6 अंकाः। लोचनकारः अभिनवगुप्तः तापसवत्सराज नाटक विषये लोचनटीकायां किम् अवोचत्? उत्कंपिनी भयपरिस्खलिता सुकान्ता ते लोचने प्रतिदिशं विधुरे क्षिपन्ति। क्रूरेण दारुणतया सहसैव दग्धा धूमाग्नितेन दहनेन न वीक्षितासि। अनङ्गहर्षस्य समयः कः? 800 to 900 विक्रमाब्दः। अनङ्गहर्षः कयोः अन्तरालवर्ती नाट्यकारः आसीत्? भवभूति आनंदवर्धनयोः। अनङ्गहर्षं के कवयः समुद्धृतवन्तः स्वेषां ग्रन्थेषु? राजशेखर, कुन्तक, भोज, मम्मट, हेमचन्द्रादयः इति। तापसवत्सराज नाटके का कथा वर्णिता? वत्सराज उदयनस्य कथा वर्णिता। लावणकग्रामे का दग्धा आसीत्? वासवदत्ता। वत्सराजः कः? उदयनाः। वासवदत्ता दग्ध विषयम् आकर्ण्य कः खेदम् अन्वभूत्? उदयनाः। कः राज्यमुज्झित्वा सन्यासी भवितुम् अवाञ्छत्? उदयनाः। निराशोदयनाः केन जीवनावसानं कर्तुम् अभ्यलसत्? नद्यामात्मप्रवाहेण। उदयनसदृशी नद्यामात्मप्रवाहेण जीवनावसानं कारयितुं नदीकुलं प्रति का अगच्छत्? वासवदत्ता। तापसवत्सराज नाटके कस्य नाट्यकारस्य प्रभावः दृश्यते? भवभूतेः। यथा भवभूतिः उत्तररामचरित नाटके कामन्दकी बौद्धभिक्षुकी उल्लिखिता, तथैव तापसवत्सराजे अनङ्गहर्षः कस्याः बौद्धभिक्षुक्याः नामोल्लेखम् अकरोत्? सांकृत्यायन्याः। तापसवत्सराज नाटके अंगीरसः कः? करुणरसः। अनङ्गहर्षस्य नामान्तराणि कानि? मातृराजः, मायुराजः, माउराजः इत्यादीनि। उदात्तराघवं
इत्यस्य नाटकस्य प्रणेता कः? मायुराजः अथवा मातृराजः अथवा माउराजः अथवा अनंगहर्षः। मायुराजं कः कविः अस्मरत्? राजशेखरः काव्यमीमांसायां यथा माउराजो नान्यः कलयुरी कविः इति। अत्र एतावत् पर्यन्तं मया 37 भागस्य विषये आलोचना कृता। श्वः 38 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।